जय श्रीमन्नारायण। उत्तर अमेरिकायां अर्कन्सा नगरे बेंटनविल क्षेत्रे स्थित श्री रामानुजदास श्रीमन् वेणुगोपाल महोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। चतुर्दशोऽध्यायः गुणत्रयविभागयोगः दशमः श्लोकः। रजस्तमश्च अभिभूय सत्वं भवति भारत। रजस्सत्वं तमश्चैव तमस्सत्वं रजस्तथा। ओम। गीताचार्यः श्रीकृष्णपरमात्मा सार्जुनम् अस्मान् सर्वान् गुणत्रयविभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, सत्त्वगुणः रजोगुणः तथा तमोगुणः एते त्रयः गुणाः शरीरस्थ आत्मनि सदैव वर्तन्ते। अपि च कदाचित् सत्त्वगुणः प्रधानं भवति तथा रजोगुणं तथा तमोगुणं दमयति। कदाचित् रजोगुणः प्रधानं भवति सत्त्वतमगुणौ दमयति, तथा कदाचित् तमोगुणः प्रधानं भवति सत्त्वरजगुणौ दमयति। श्रीकृष्णपरमात्मा अत्र वर्णयति यत् सत्त्वगुण रजोगुण तथा तमोगुणाः सदा अस्माभिः वर्तन्ते। अपि च अस्माकं व्यवहारः एकगुणप्रधानेन तथा अन्यद्विगुणदमनेन च भवति। सत्त्वगुण रजोगुण तथा तमोगुणानां प्राधान्यम् अस्माकं पूर्वजन्मकृतकर्मणः प्रभावेन तथा अस्माकम् आहारप्रभावेन च भवन्ति। अतः सत्त्वगुणं वर्धयितुं रजोगुणं तथा तमोगुणं न्यूनीकर्तुं गुणत्रयैः बद्धाः न भवितुं च वयं सर्वे स्वस्वकर्माणि श्रीकृष्णपरमात्मने कृतसेवा इति मत्वा तथा वयं श्रीमन्नारायणस्य हस्ते साधनानि इति अवगच्छन्तः स्वनियमितकर्माणि कुर्मः। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः श्रीमन्नारायणप्राप्तिः एव जीवलक्ष्यम् इति मत्वा तदर्थं शरीरस्य सदुपयोगं कुर्वन्तः श्रीमन्नारायणे शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजस्सत्वं तमश्चैव तमस्सत्वं रजस्तथा। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः अष्टादशे अध्याये पञ्चषष्टिश्लोकात् सप्ततिश्लोकेषु अष्टविषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् अष्टविषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत्, करिष्ये वचनं तव, इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु।
एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुग्रहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। रजस्तमश्च अभिभूय सत्वं भवति भारत। रजस्सत्वं तमश्चैव तमस्सत्वं रजस्तथा। ॐ रजस्तमश्चाभिभूय सत्वं भवति भारत। रजस्सत्वं तमश्चैव तमस्सत्वं रजस्तथा। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्त्वा वयं नारायण अस्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवम् ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 भक्तैः सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 मण्डलं च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये।